येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्कर्मरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्यत वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तर्हि अद्य वयम् इदानीं हर्षः अपि आगतः अस्ति। अस्तु, वयं ह्यः यञ् इति सूत्रपर्यन्तं दृष्टवन्तः। यञ् इति सूत्रपर्यन्तम् अस्माकम् अध्ययनं जातं। यञ् इति सूत्रे वयम् एतद् दृष्टवन्तः, गोत्रे यदि यञन्तम् अञन्तं च तदवयवयोः एतयोः लुक् स्यात् तत्कृते बहुत्वे न तु स्त्रियाम् इति तावत्पर्यन्तं वयं दृष्टवन्तः। अर्थात् अयं यञन्त अनन्तरम् अञन्तशब्दानां तदवयवयोः किं भवति, एतयोः लुक् स्यात् तत्कृते बहुत्वे इति। यत्र तत्कृतबहुत्वम् अर्थात् यञन्तस्य अनन्तरम् अञन्तस्य यदा बहुत्वविवक्षा भवति तत्र साक्षात् बहुत्वविवक्षा भवति, तत्र किं भवति इति, तत्र लुक्लोपः भवति इति। यत्र साक्षात् नास्ति गौणः भवति, यत्र मुख्यार्थः नास्ति, यत्र गौणार्थः भवति तत्र तु लुक्लोपः न भवति। यत्र गौणार्थः तस्य उदाहरणमपि वयं दृष्टवन्तः। तत्र तस्य एतद् वयं दृष्टवन्तः तत्कृते इति। यत्र प्रियगार्ग्याः इति, प्रियगार्ग्याः इत्यत्रापि गार्ग्यशब्दः तु अस्ति, बहुवचनविवक्षा अपि अस्ति, परन्तु गार्ग्यस्य बहुवचनविवक्षा नास्ति। तत्र प्रियः गार्ग्यः येषां तेषां बहुवचनविवक्षा अस्ति। यस्य प्रिय गार्ग्यस्य ये प्रियाः जनाः, गार्ग्यः येषां जनानां कृते प्रियः, तेषां बहुत्वम् अस्ति तत्र, न तु गार्ग्यस्य बहुत्वम्। गार्ग्यस्य बहुत्वं नास्ति, तेन कारणेन तत्र गार्ग्यशब्दस्य लुक्लोपः न भवति। अनन्तरं स्त्रियां तु न भवति इति उक्तम्। एतद् प्रवराध्याय प्रसिद्धमिह गोत्रं तेन इह न पौत्राः दौहित्राः इति पर्यन्तं वयं तावत्पर्यन्तं वयं ह्यः दृष्टवन्तः। तदनन्तरं पुनः अग्रिमं सूत्रमस्ति मधु बभ्रुवोः ब्राह्मणकैशिकयोः इति सूत्रम्। अत्र सर्वत्र गोत्रविशेषं दर्शयति। अर्थात् अस्मिन् वंशे एषः जातः चेत् एतस्मात् एवं, यदि अस्मिन् वंशे नास्ति केवलम् अन्यवंशे अस्ति चेत् भिन्नम् इति गोत्रापत्यं प्रतिपादयति। तत्र मधु बभ्रुवोः ब्राह्मणकैशिकयोः इति सूत्रम्। किमस्ति? मधु बभ्रुवोः ब्राह्मणकैशिकयोः इति तत्र सूत्रमस्ति। अर्थात् तत्र किं किं भवति मधु बभ्रुवोः, तत्र किं किम्, एकनिमेषः, तत्र किं किम् अनुवृत्ति भवति, गर्गादिभ्यो यञ् इति अनेन सूत्रेण यञ् प्रत्ययः विधीयते। यञ् प्रत्यय गोत्रे यञ्, गोत्रार्थे यञ् प्रत्यय विधायकं सूत्रम्। गोत्रार्थे यञ् प्रत्यय विधायकं सूत्रं। गर्गादिभ्यो यञ् इति सूत्रादि यञ् इति अनुवर्तते। गर्गादिभ्यो यञ् इति तत्र शब्दद्वयं के कौ शब्दौ, मधु इति शब्दः, बभ्रु इति शब्दः। एतद् नामवाची शब्दः, कस्यचित् ऋषेः नाम मधु इति बभ्रु इति। तेषां मधु इति यदि ब्राह्मणः इति अस्ति तर्हि मधु शब्दात् गोत्रार्थे यञ्। अगर यदि मधु ब्राह्मणः अस्ति गोत्रार्थे यञ् प्रत्ययः भवति। अनन्तरं कैशिकगोत्रे जातः, कैशिकगोत्रे जातः अर्थात् ब्राह्मणगोत्रवाच्य, यदि मधु ब्राह्मणगोत्रवाच्यमस्ति तर्हि तस्य गोत्रापत्यम् इत्यर्थे यञ् प्रत्ययः। अनन्तरं बभ्रु कैशिकगोत्रे यदि जातः अस्ति चेत् तस्य बभ्रोः गोत्रापत्यम् इत्यर्थेपि यञ् प्रत्ययः। तदेव यथासङ्ख्यम् अनुदेशः, यथासङ्ख्यं द्रष्टव्यम्। अर्थात् ब्राह्मणगोत्रे जातः मधु
तस्य गोत्रापत्यम् इत्यर्थे यञ् प्रत्ययः कैशिक गोत्रे जातः यः बभ्रू तस्य गोत्रापत्यम् इत्यर्थे भी किं भवति तस्य गोत्रापत्यम् इत्यर्थे भी यञ् प्रत्ययः एवं गोत्रार्थे यञ् प्रत्ययः भवति इति आशयः तत्र अर्थात् कैशिक यदा यदा तस्य उदाहरणद्वयं तत्र दत्तं किं किम् अस्ति यदि माधव्यो ब्राह्मणः माधवो अन्यः बाभ्रव्यः कौशिकः ऋषिः बाभ्रवो अन्यः इति तत्र एवं तत्र उदाहरणानि दत्तानि सन्ति तत्र वयं पश्यामः तत्र किं किम् अस्ति तत्र पश्यतु तत्र प्रक्रियां पश्यतु कथमस्ति मधुशब्दात् माधवार्थे मधुशब्दात् किं भवति तत्र यञ् प्रत्ययः भवति अर्थात् ब्राह्मण क्षम्यताम् मधुशब्दः प्रक्रिया कृता मधुशब्दः मधुशब्दात् यञ् प्रत्ययः भवति चेत् नित् भवति इति कृत्वा आदिवृद्धि तर्हि माधु यञ् इति भवति माधु यञ् मधु इत्यस्य मधोः गोत्रापत्यम् इति विग्रहः मधोः गोत्रापत्यं मधु य ओर्गुणः इति सूत्रम् ओर्गुणः इति सूत्रेण गुणः भवति उकारस्य गुणः तर्हि किं भवति माधो य अनन्तरं किं भवति तत्र किं भवति आवादेशः भवति खलु वान्तोयि प्रत्यये इति सूत्रं स्मरतु वान्तोयि प्रत्यये इति सूत्रेण तत्र किं भवति अवादेशः भवति तर्हि माधव य माधव्य इति रूपं भवति माधव्य इति रूपं सामान्यतः मधु इति कश्चन तस्य यदि गोत्रापत्यं भवति सः यदि ब्राह्मणगोत्रे नास्ति तर्हि तस्य गोत्रापत्यम् इत्यर्थे माधवः इति शब्दः भवति मधोः तत्र सामान्यशब्दः मधवः ब्राह्मणेतर मधु ब्राह्मणगोत्रेतर मधु अस्ति चेत् तस्य पुत्रः माधवः मधु तत्र किं भवति माधवो अन्यः इति अस्ति अण् प्रत्ययः भवति अण् प्रत्ययः भवति सामान्यं तस्य अपत्यम् इति अण् प्रत्ययः भवति अण् प्रत्ययः भवति चेत् मधु अण् एवमेव प्रक्रिया तु समाना अस्ति भेदः नास्ति मधु अण् नकारस्य संज्ञालोपः आदिवृद्धि माधु अ ओर्गुणः इति गुणः तर्हि माधो अ एवम् अवादेशः माधो तत्र एचोयवाय तत्र वान्तोयि प्रत्ययेन भवति तत्र या नहि न तत्र किं भवति एचोयवायावः इति अवादेशः माधवः माधव इति प्रातिपदिकं सुप्रत्यये रुक्ते विसर्गे माधवः इति भवति माधवो अन्यः बाभ्रव्यः कैशिकर्षिः इति बभ्रु कैशिकगोत्रे जातः बभ्रु तस्य गोत्रापत्यं बभ्रोः गोत्रापत्यम् इत्यर्थे एवमेव समानं भवति बभ्रूयञ् भवति
अनन्तरं पुनः ओर्गुणः इति तत्र बभ्रो अनन्तरम् आदिवृद्धि बाभ्रो आदिवृद्धि भवति चेत् बाभ्रो य अवादेशः बाभ्रव य बाभ्रव्य इति रूपं भवति बाभ्रव्य सुप्रत्यये ऋत्वे विसर्गे बाभ्रव्यः इति भवति बाभ्रव्यः इति हाँ यदि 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 सः कैशिकगोत्रे नास्ति चेत् बाभ्रवो अन्यः तत्र एवमस्ति तत्र पश्यतु बभ्रु शब्द तत्र बाभ्रवः इति सैत् बभ्रु अण्ण बाभ्रो अण्ण बाभ्रव अवादेशः बाभ्रवः इति भवति बाभ्रवो अन्यः इति तत्र अग्रे अस्ति किं अत्र किमस्ति अयं शब्दः बभ्रु शब्दस्य गर्गादिगणेपि अस्ति अत्र गर्गादिगणेपि अस्ति गर्गादिभ्यो यञ् इति सूत्रं गर्गादिगणपठितशब्दः एषः तर्हि गणपठितशब्दः पुनः अत्र किमर्थं तत्रापि यञ्प्रत्ययः भवति अयं शब्दः बभ्रु शब्दः गर्गादिगणे अपि पठितः शब्दः अस्ति तर्हि गर्गादिभ्यो यञ् इति सूत्रेणैव तत्र यञ् प्रत्ययः भवति तर्हि विशेषतया पुनः अत्र किमर्थं यञ् प्रत्ययार्थं एतस्य शब्दस्य प्रयोगः कृतः अर्थात् द्वयं कार्यं किमर्थम् अर्थात् पूर्वमेव उक्तं गर्गादिभ्यो यञ् इति गर्गादिभ्यो यञ् इति गणे बभ्रु शब्दः अन्तर्भूतः अस्ति तर्हि अत्र वदति बभ्रु शब्दस्य गर्गादिपाठात् सिद्धे अपि गर्गादिपाठात् गर्गादिगणपाठात् यञ् प्रत्यये सिद्धे अपि अत्र नियमार्थमिदं सूत्रम् अर्थनियमार्थमिदम् इत्युक्ते नियमः कः गर्गादिगणे तत्र एकलाभः एषः वदति अत्र इतोपि वदति अर्थात् बभ्रु इति शब्दस्य कैशिक ऋषिगोत्रे वाच्ये एव किं भवति यञ् प्रत्ययः भवति इति अत्र नियमः क्रियते एव अर्थात् बभ्रु शब्दस्य बभ्रु इत्यस्य किं भवति यदि ऋषिवाचक कैशिक ऋषिवाच्यः अस्ति चेदेव सः ऋषिवाच्यः अस्ति चेदेव कैशिक ऋषिवाच्यः अस्ति चेदेव यञ् प्रत्ययः भवति इति अत्र नियमः क्रियते नियमः अस्ति किमस्ति नियमस्य लक्षणमेवमस्ति खलु पुनः अपि यदा एकवारं किमस्ति नियमलक्षणं किमस्ति सिद्धे सत्यारम्भः नियमः तर्हि अत्रापि सिद्धे सत्यारम्भः अर्थात् गर्गादि गणपठिते यञ् प्रत्यये सिद्धे पुनः आरम्भः अत्र तस्य लाभः नाम अर्थात् बभ्रु शब्दः यदि कैशिक ऋषिवाच्यः अस्ति चेदेव यञ् प्रत्ययः भवति अन्यथा न भवति इत्यर्थः नियमार्थम् इदं सूत्रम् गर्गादिपाठफलं तु इतोपि एकं पाठफलमपि तत्र लाभः इतोपि अस्ति तर्हि एकत्र भवतु पुनः उभयत्र किमर्थम् एषः अपि प्रश्नः भवति यदि गर्गादिभ्यो यञ् इति कृत्वा पुनः अत्र किमर्थं करोति एकत्र भवतु तर्हि गर्गादिपाठेन कः लाभः इति चेत् तत्र एतदपि अस्ति गर्गादिपाठफलं तु लोहितादिकार्यम् अर्थात् गर्गादिगणस्य अन्तः लोहितादिगणः इति एकः लघुगणः अस्ति गर्गादिभ्यो यञ् इति सूत्रे गर्गादिगणस्य अन्तः अन्तर्गतगणः कः गर्गादिगणस्य अन्तर्गत लोहितादि केचन शब्दाः सन्ति लोहितादि इति एकः लघुगणः अस्ति तस्मिन् गणे अयं शब्दः अस्ति बभ्रु तेन किं भवति इत्युक्ते तत्र लोहितादिगणमे बभ्रु शब्दः अस्ति इति कृत्वा तत्र स्त्रीत्वविवक्षायाम् अर्थात् बभ्रु शब्दात् स्त्रीत्वविवक्षायाम् अग्रे वयम् एकं सूत्रं पठामः तत् सूत्रमस्ति सर्वत्र लोहितादिकतन्तेभ्यः इति सर्वत्र लोहितादिकतन्तेभ्यः इति तत्र तत् सूत्रं अस्ति मनोरमायाम् अस्ति भवन्तः द्रष्टुं शक्नुवन्ति सर्वत्र लोहितादिकतन्तेभ्यः इति बभ्रोः
गोत्रापत्यं स्त्री इति विग्रहः किं रूपं प्राप्नोति तेन तेन एतद् रूपं प्राप्नोति किं बाभ्रव्यायणी इति रूपं किमस्ति बाभ्रव्यायणी इति रूपसिद्धि भवति अर्थात् गर्गादिगणस्य अन्तर्गतगणः अस्ति लोहितादिगणः लोहितादिगणे ये शब्दाः भवन्ति तेषां स्त्रीत्व विवक्षायां गोत्रापत्यं स्त्री इति विवक्षायां तत्र किं भवति गर्गादियनि बाभ्रव्य शब्दात् किं भवति बाभ्रव्य इति शब्दः तु अस्ति गोत्रादिभ्यो गर्गादिभ्यो यञ् प्रत्ययः अस्ति तत्र यञ् प्रत्ययः भवति तत् पूर्वं वयं दृष्टवन्तः बाभ्रव्य इति प्रातिपदिकं तु अस्माकं हस्ते अस्ति बाभ्रव्य तर्हि एतेन सूत्रेण स्त्रीत्व विवक्षायां किं भवति प्रत्ययः तर्हि बाभ्रव्य शब्दात् बाभ्रव्य इति बभ्रोः गोत्रापत्यम् इत्यर्थे पूर्वमेव वयं गर्गादिभ्यो यञ् इति सूत्रेण यञ् प्रत्ययः कृतः तर्हि तस्मात् पुनः लोहितादिगणे अस्ति इति कृत्वा सर्वत्र लोहितादिकतन्तेभ्यः इति सूत्रेण तत्सूत्रम् अनन्तरं पठामः इदानीं केवलं सूत्रं शृणोतु तावदेव ष्फ इति प्रत्ययः भवति ष्फ तर्हि स्त्रीत्वविवक्षायाम् अयं प्रत्ययः स्त्रीत्वविवक्षायाम् अयं प्रत्ययः इति कृत्वा तत्र किं भवति तत्र ष्फ इति फ आदेशः भवति फ प्रत्ययः भवति ष्फ षकारस्य इत्संज्ञालोपः फ पुनः भ इत्यस्य आयनेयनीयः इति आयन आदेशः तर्हि तत्र किं भवति बभ्रव्य आयन बाभ्रव्य आयन इति भवति बाभ्रव्य आयन ठीक है तदनन्तरं पुनः किं भवति यस्य इति चैत्य अकारलोपः तर्हि बाभ्रव्य आयन बाभ्रव्यायन इति भवति बाभ्रव्यायन इति शब्दः वस्तुतः अयं शब्दः बाभ्रव्यायन इति शब्दः इदानीं बाभ्रव्यायन इति स्त्रीत्वविवक्षायामेव आगतमस्ति कारणं गोत्रापत्यं स्त्री इत्यर्थे एव अयं प्रत्ययः अभवत् परन्तु तत्र कश्चन नियमः एवमस्ति अयं प्रत्ययः ष्फ इति प्रत्ययः षकारः इत्यस्ति इति कृत्वा षित् अस्ति इति कृत्वा तत्र निश्चयेन तत्र षित् गौरादिभ्यश्च इति सूत्रेण तत्र ङीषु प्रत्ययः तु भवत्येव तत्र षित् गौरादिभ्यश्च इति तत्र ङीष् प्रत्ययः कारणं किं वस्तुतः तत्र स्त्रीत्वविवक्षा तु आगता अस्ति ष्फ प्रत्ययेन परन्तु तेन पूर्णं न भवति तत्र षित् गौरादिभ्यश्च इति सूत्रेण तत्र किं भवति विशेषतया तत्र ङीष् भवति तर्हि बाभ्रव्यायन इ बाभ्रव्यायनी इति भवति तत्र अट्कुप्पाङ्गणं गवायेपि इति यस्यति चैति अकारलोपः बाभ्रव्यायन इ यस्यति अट्कुप्पाङ्गणं गवायेपि इति णत्वं बाभ्रव्यायणी इति रूपं तत्र बभ्रु शब्दस्य इदानीं गोत्रापत्यस्य पुनः गोत्रापत्यं स्त्री इत्यर्थः तत्र बभ्रु बाभ्रव्यायणी इति शब्दः अस्तु अयम् अत्र अग्रिमं सूत्रं पश्यामः एतत् सूत्रम् अग्रे गच्छामः खलु बाभ्रव्यायण कपिबोधादाङ्गिरसे इति अग्रिमं सूत्रम् कपिबोधादाङ्गिरसे इति कपिबोधादाङ्गिरसे अंगिरस गोत्रम् आंगिरस गोत्रे जातः कपि इति कश्चन बोध इति अपरः एते सर्वे शब्दाः प्रचलिताः शब्दाः इति कृत्वा पाणिनिना अत्र आनीताः
अर्थात् एते सर्वे एकैकप्रदेशे प्रचलिताः शब्दाः। तत्र कपिबोधादाङ्गिरसे इति गोत्रे यज्ञ स्यात्। गोत्रार्थे यज्ञप्रत्यय विधायकं सूत्रम्। तत्र किं किम् अनुवृत्ति अस्ति? गर्गादिभ्यो यज्ञ इति सूत्राद् यज्ञ इति अनुवृत्ति अस्ति। गोत्रे इति अस्ति, तस्य अपत्यम् एतत् सर्वम् एतत् नियमानुसारं तत्र एतत् सर्वं भवति। विधिसूत्रमस्ति। तत्र किमस्ति? सूत्रस्य अर्थः तु किमस्ति? गोत्रे यज्ञ स्यात् इति शेषपूरणमिदम्। अर्थात् कपिशब्दात् किं किं भवति? तत्र पश्यतु, कपिशब्दात् बोधशब्दात् च अंगिरसात्मके गोत्रे गम्ये यज्ञ स्यात् इत्यर्थः। अर्थात् कपिशब्दः अनन्तरं बोधशब्दः एतेभ्यः किं भवति? अंगिरसात्मके गोत्रे गम्ये, अंगिरस गोत्रे वाच्ये। अर्थात् अंगिरसे गोत्रे जातः कपि, अंगिरसे गोत्रे जातः बोधः, एतेषां किं भवति? गोत्रापत्यम् इत्यर्थे यज्ञप्रत्ययः भवति इत्यर्थः। अंगिरस गोत्रे जातः चेत् अन्यथा न, अन्यथा बहिः कोऽपि कपिः जातः तस्य तथा न भवति, तस्य भिन्नप्रत्ययः भवति। तत्र पश्यतु, उदाहरणं काप्यः बौद्धः इति उदाहरणद्वयं। काप्यः बौद्धः। काप्यः इति कपि इति कश्चन, यदा कपि इति अस्माकं बन्धर् इति कपि नास्ति, वानरः इत्यर्थे कपि नास्ति। अत्र कस्यचित् नाम कपिलः इत्यादिकं वदति खलु, कपि इति शब्दः भवति तत्र। कपि इति अनन्तरं बोध इति। तर्हि कपेः गोत्रापत्यं, परन्तु सः अंगिरसगोत्रे जातः इति अत्र अर्थः अस्ति। कपेः गोत्रापत्यं, कपेः गोत्रापत्यम् इत्यर्थे, कपेः गोत्रापत्यम् इत्यर्थे कपि यज्ञ, कपेः गोत्रापत्यम् इत्यर्थे कपि यज्ञ। यकारः इत्त य आदिवृद्धि, तर्हि किं भवति? कापि य आदिवृद्धि भवति चेत् कापि य। यस्य इति च इति इकारलोपः, तर्हि काप् य, काप् य, काप्य, काप् य, काप्य, काप्य इति प्रातिपदिकं। तस्मात् ऋत्विविसर्गे तत्र सुप्रत्यये प्रथम एकवचने सुप्रत्यये ऋत्विविसर्गे ततः किं भवति? तत्र काप्यः इति रूपं भवति। तर्हि तत्र अग्रिमम् उदाहरणं तत्र स्पष्टमस्ति। तत्र किमस्ति? तत्र बौद्धः इति रूपं भवति। बौद्धः इति रूपं भवति। बौद्धः इत्यत्र किमपि नास्ति। बौद्धः इत्यत्र बोधः इति अस्ति। यः बोधः, बोधशब्दात् बोधशब्दात् यज्ञप्रत्ययः बोधय आदिवृद्धि बौधय, यस्य च इति अकारलोपः बौधय बौद्ध्य इति अस्ति। बौधय बौद्ध्य। प्रातिपदिकमप सुप्रत्यय ऋत्वे प्रथम एकवचने सुप्रत्यय ऋत्वे विसर्गे बौद्धः इति रूपं भवति। तत्र यदि अयं शब्दः कपि अनन्तरं मधु, यदि तौ द्वौ शब्दौ अपि अंगिरसवाची नास्ति, अंगिरसगोत्रे जातौ न, तर्हि किं भवति तत्र रूपं? तत्र तु अयं यज्ञप्रत्ययः न भवति। तत्र कापेयः बौद्धिः इति रूपं भवति। अत्र गोत्रस्य
विषयः अस्ति तत्र इतश्चानिचः इति सूत्रमस्ति एकं सूत्रं तत्र अस्ति किमस्ति पश्यतु अत्र इतश्चानियः इति इतश्चानियः इति सूत्रेण तत्र किं भवति तत्र इति एकमस्ति ठक् आम् ठक् प्रत्ययः भवति तत्र ठक् प्रत्ययः भवति चेत् ठक् प्रत्ययस्य ककारः इत्तस्ति कित्तस्ति ठक् प्रत्ययस्य किं भवति आयनेयीनीयः इति सूत्रेण तत्र किं भवति ए आदेशः भवति तर्हि किं भवति काप काप एय इति भवति काप एय आयनेयीनीय सूत्रेण काप एय इकारस्य लोपः तु भवति एव पूर्वमेव यस्य इति चेत् इकारलोपः तु भवति तर्हि काप एय कापेय इति रूपं भवति कापेयः प्रातिपदिकं सुप्रत्यये विसर्गे कापेयः पुनः एकवारं वदामि कपि इति शब्दः कपि इति शब्दात् तत्र एकं सूत्रम् आगतं तत् सूत्रं तु अस्माभिः इदानीं पठितं न तद् सूत्रं वयम् अग्रे पठामः यदा एतानि सर्वाणि सूत्राणि तद्धितप्रकरणे अग्रे अग्रे यानि सूत्राणि यदा वयम् आरम्भतः अत इञ् इति उक्तवन्तः इदानीम् अत इञ् वयं पठितवन्तः एवमेव गर्गादिभ्यो यञ् गर्गादिभ्यो यञ् इति वयम् उक्तवन्तः तदपि पठितवन्तः एवं एतानि सूत्राणि अग्रे भवन्ति तर्हि तेन कारणेन अहम् इदानीं तावद् विवरणं न करोमि इतश्चानियः इति सूत्रेण तत्र ढक् प्रत्ययः तत्र ए आदेशः भवति चेत् कपि एय आदिवृद्धि कापि एय तदनन्तरं किं भवति तत्र इकारलोपः भवति चेत् काप एय कापेय इति रूपं भवति परन्तु यदि बोधशब्दः यदि आङ्गिरसवाची नास्ति चेत् भवति तत्र बोधशब्दात् तद् बाह्वादिगणे अस्ति बाह्वादिगणे पठितः शब्दः बोधशब्दः तेन किं भवति तत्र बोधशब्दात् बाह्वादिभ्यश्च इति सूत्रेण इञ् प्रत्ययः भवति बाह्वादिभ्यश्च इति सूत्रेण इञ् प्रत्ययः भूत्वा बोध इञ् इति भवति अनन्तरं बौध इञ् ञकारस्य लोपः बौद्ध इञ् अनन्तरं यस्य इति च इति अकारलोपः बौध इञ् बौधि इति भवति बौधिः सुप्रत्यये विसर्गे बौधिः अत्रापि एवमस्ति अत्रापि वयं विषयः अस्ति किञ्चित् पूर्वतनविषयः कपिशब्दः अपि गर्गादिगणे पठितः शब्दः कपिशब्दः अपि गर्गादिगणे पठितः शब्दः गर्गादिगणे पठितः शब्दः तर्हि तत्रापि यञ्प्रत्ययः पूर्वमेव आगतः क्षम्यतां भवन्तः किञ्चित् म्यूट् कुर्वन्तु सर्वे कृपया यदि आवश्यकता भवति भवन्तः मम ध्वनिः मह्यं श्रूयते किञ्चित् अहं डिस्टर्ब् भवामि म्यूट् करोति चेत् वरं यदा अहं प्रश्नान् पृच्छामि तथा भवन्तः अन्म्यूट् कृत्वा वदन्तु प्रियङ्का भवती म्यूट् करोतु अस्तु तर्हि गर्गादिभ्यो यञ् इति सूत्रे कपि इति शब्दः पठितः अस्ति चेदपि पुनः अत्र किमर्थम् इत्युक्ते तस्य एषः लाभः कः लाभः अत्र आङ्गिरसार्थे अस्ति चेदेव तत्र यञ् प्रत्ययः भवति इति नियमः क्रियते अत्रापि नियमः
अत्रापि नियमार्थम् अयं नियमार्थम् बोधशब्दस्य तु तथा नास्ति। बोधशब्दस्य तु स्वतन्त्रविधानमस्ति, तस्य तु पूर्व तत्र नास्ति इत्यर्थः। एवं तर्हि वयम् एवम् इदानीं तावत्पर्यन्तं दृष्ट्वा इदानीम् अग्रिमसूत्रं प्रति वयं गच्छामः। इदानीम् एतत् जातं किं कविबोधादाङ्गिरसे इति सूत्रं तु जातम्। इदानीम् अनन्तरं पुनः इदानीम् अग्रिमं सूत्रं वतण्डाच्च इति सूत्रं। वतण्डाच्च इति सूत्रं। वदण्डात् च इति सूत्रं, द्विपदं सूत्रम्। आङ्गिरसगोत्रे जातात् किं वदति वतण्डः इति कश्चन। वतण्डात् किं भवति तत्र वतण्डात् अनन्तरं किं किम् अनुवर्तते तत्र अन्य सर्वं समानं। यञ्यति गर्गादिभ्यो यञ्यति यञ् अनुवर्तते। पुनः किं किम् अस्ति तत्र पश्यतु। वतण्डशब्दः अपि एवमेवमस्ति। वदण्डशब्दस्यापि गर्गादिगणेऽपि वदण्डशब्दः अस्ति, शिवादिगणेऽपि अस्ति। तथापि अत्र पुनः किमर्थम् क्रियते किम् अङ्गिरसे गोत्रे एव यज् अङ्गिरसे यञेव इति नियमार्थम् इदं सूत्रम्। यञ् इत्यादि गर्गादिभ्यो यञ् इति यञ् प्राप्नोति, शिवादिभ्यो अण् इति अण् प्राप्नोति। प्राप्तयोः अङ्गस्य अर्थात् नियमः क्रियते। अत्र नियमार्थमिदम् इति दत्तम्। वदण्डाच्च आङ्गिरसे इत्येव। तर्हि किं रूपं भवति वातण्ड्यः इति रूपं भवति। किं वातण्ड्यः तत्र पश्यतु। वातण्डी इति कस्यचित् नाम। वतण्डस्य गोत्रापत्यं। वतण्डस्य गोत्रापत्यं इत्यर्थे किं भवति वतण्डस्य गोत्रापत्यं